दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धे ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायास्तप आर्जवम् अहिंसा सत्यमक्रोध त्यागशान्तिरपैशुनम् दया भूतेषु माधवं हीनचापलम् तेजक्षमा धृति शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं देवी अभिजातस्य भारत गर्भो दर्भोऽभिमानश्च क्रोधपारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरी देवी सम्पद्विमोक्षाय निबद्धाय सुरीमता आशु च सम्पदं देवी अभिजातोऽसि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् एव आसुर एव च देवो विस्तरश प्रोक्ता आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुरा न शौचं नाभिचाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वर अबलस्परसम्भूतं किमन्यकामहैतुकम् एतां दृष्टिमवष्टव्या नष्टात्मानो न बुद्धया प्रभवन्विप्रकर्माणा क्षयाय जगदोहिता काममाश्रित्य दुष्पूरं दम्भमानमनाधिका मोहाद्विलीला सद्ग्रामान् प्रवर्तन्ते शुचीव्रता चिन्तामपरिमेयां च प्रलयान्तां वासिता कामोपभोगपरमा एतावति निश्चिता आशापाशशनैर्बन्धा कामक्रोधपरायणा ईहन्ते कामभोगार्थम् अन्यायेन प्रसञ्जयात् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीर्णमपि मे भविष्यति पुनर्धनम् असौ मया हतशत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं परवान् सुखी आढ्योऽपि जनवानस्मि कोऽन्योऽस्ति सचो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिता अनेकचित्तविभ्रान्ता मोहजालसमावृता प्रसक्ता कामभोगेषु वदन्ति नरकेषु च आत्मसम्पादिता स्तब्धा धर्मानमदानिता यजन्ते नाम यज्ञस्ते दर्भेनाविधिपूर्वकम् अहङ्कारं परं दर्पं कामक्रोधं च संस्कृता मामात्मपरदेहेषु प्रविशन्तो यसूयका तानहं दिशतक्रूरान् संसारेषु